जय माता जी की। अष्टम अध्याय रक्त बीजवत। यदि आपने चैनल को सब्सक्राइब नहीं किया है तो सब्सक्राइब अवश्य करें, वीडियो को लाइक शेयर करें। ध्यानम। ओम अरुणां करुणातरंगिताक्षीं नतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरः मित्यव विभावै भवानी मा। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये गौरी नारायणी नमोस्तुते। ओम ऋषिर्वाच चंडे च निहते दैत्ये मुंडे च विनिपातिते बाहुलेषु च सैन्येषु चैतेष्वसुरेश्वरः ततः कोपराधीनचेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामातिदेशः अद्य सर्वबलैर्दैत्यः षट्शतीरुदायुधः शम्भूनां चतुर्शतैर्निर्यान्तः सौबलैर्वृतः कोटिवीर्याणि पञ्चाशत् सुराणां कुलानि वै शतं कुलानि धम्राणां निर्गजन्तुमवाज्ञयः कालकादो हृदा मौर्यः कालकय्यस्तासुरः युद्धाय सज्जा निर्यान्तु आज्ञयः त्वरिता मम इत्याज्ञाप्यः सुरपतिः शुम्भभैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणां जास्वने पूर्यामास धरणी गगनान्तनन्तरां तदा सिंहो महानादमतीव कृत्वा नृपः घण्टास्वनेन तन्नादमम्बिकः चाबृह्यत धनुर्जा सिंहघण्टानां नादापोरिद्दिङ्गमुखा निनादैर्भीषणे काले जिज्ञे विस्तारितानना तम निनादम् उपसुत्य दैत्यसैन्यश्चतुर्दिशां देवी सिंहस्तथा काली सरसे परिवारितः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामारसिंहानां मतिवीर्यबलान्विता ब्रह्मेश गुह विष्णूनां तथेन्द्रश्च शक्तयः शरीरेभ्यः विनिष्क्रम्य तद्रूपे चण्डिकां युयो यस्य देवस्य रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिर्सुरानियोत्तम मायया हंसयुक्तविमानाग्रहे साक्षसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृखारूढा त्रिशूला वरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवर्वाहना योध्यम अभ्याय दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवीर्शक्तिरा क्रीडाप्री संस्थिता शङ्खचर्कगदा शाङ्खं खड्गहस्ताभ्युपाय यज्ञावरः वाराहमतुलं रूपं या बिभ्रत हरे शक्तिं साप्यय तत्र वाराहिं बिभ्रति तनों नारसिंही नरसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेपा सिप्ता नक्षत्र संहतिः वज्रहस्ता तथैवेन्द्री गजराजो प्रीस्थिता प्राप्ता शस्त्रनयना यथा शक्रस्तथैव सा ततः परिव्रतस्ताभिर्ऋषानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरातु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रहा शिवा शतनिनादिनी स चाह धूम्रजटिला मिशानं पराजिता दूतं त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवावती गर्वितः ये चान्ये दानवास्तत्र युद्धाय समुपस्थितः त्रैलोक्यमिन्द्र लभतां देवा सन्तु हविर्भुजा यूयं प्रयात पातालं यदि जीवितुमिच्छतः बलावले पादतः चेद्भवन्तो युद्धकाङ्क्षिणः तद्दा गच्छ तृप्यन्तामच्छिवापिशतेन वः यतो नियुक्ता दत्तेन तया देव्यः शिवः स्वयं शिवदूतीति लोक्यस्मिंस्ततः साख्यातिमागतः ते अपि सुत्ता वचो देव्यः सर्वाख्यातं महासुरः अमर्षा पुरिता जग्मुर्यत्र कात्यायनी स्थितः ततः प्रथममेवाग्रे सरशक्त्यर्ष्टिवृष्टिभिः ववर्षोरुत्ततामार्षशास्तामा देवी ममरारयः सा च तान् प्रहितान् बाणाञ्छोलशक्तिपरस्त्वा चिच्छेदलीलयाधात्मात् धनुर्मुक्तेर्महेशुभिः तस्याग्रस्तथा काली शूलपातविदारितान्
खट्वाङ्गपतितांश्चारीन् कुर्वती व्यचरतदा कमण्डलो जलाक्षेपः तवीर्यान् हतौजसा ब्रह्माणि चाकरा शत्रुन् यन यन स्म धावति माहेश्वरितशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जगान कौमारी तथा शक्त्यातिकापनः ऐन्द्रिकुलिशपतेन शतसादित्यनवः पेतरविदारिता पित्या रुधिरागप्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्टाग्रस्कृतवक्षसः वाराहमूर्त्या न पन्तश्चक्रेण च विदारिता नखेन विदारिस्ताञ्चान्यान् भक्षयन्ते महासुरान् नरसिंही च राजो नादापूर्णदिगम्बरा चण्डट्टः शैलसुरः शिवदूत्याभिदूषितः हेतुप्रतिभ्या पतितांसांश्च खादादशा तदा इति मातृगणं क्रुद्धं मृदयन्तः महासुरा दृष्टाभ्युपायैर्विधेरनेशोर्देवारिसैनिकः पलायन् प्रान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योध्यम् अभ्यः क्रुद्धो रक्तबीजो महासुरा रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पत्ति मेदिन्यां तत्प्रमाणास्तदासुरः युयुधे स गदापाणि इन्द्रशक्त्या महासुरा ततश्चेन्द्री स्ववज्रेण रक्तबीजं ताड्यत कुलिसेना हतस्यासु बहुशुश्रावशोणितां समुतस्थोस्ततो योद्धास्तद्रूपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीरात् आदरक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमः ते चापि युधोस्तत्र पुर्घा रक्तसम्भवा समं मात्रेभिरत्युग्रः शस्त्रपातातिभीषणां पुनश्च वज्रपातेन शतमस्य शिरो यदा बहवः रक्तां पुरुषास्ततो जाता शस्त्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वराम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवे सहस्रो जगद्व्याप्तं तत्प्रमाणैर्महासुरे शक्त्या जगान कौमारी वाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरा स चापि गद्यादत्यः सर्वा एवाहनतपृक्तका मातृकोपसमाविष्टो रक्तबीजो महासुरा तस्य बहुधा शक्तिशूलादिर्भिर्भुवि पपातयो वै रक्ता गस्तेनासन्तसोऽसुरः तेश्चासुरा शक्रसम्भूतेरसुरैः सकलं जगता व्याप्तम् आशिततो देवा भयमा जग्मुरुत्तममा तान् विष्टान् सुरान् दृष्ट्वा चण्डिकाः प्रासत्वरा उवाच काली चामुण्डे विस्तीर्णं वदनं कुरु मत्शस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रत्यक्षं त्वं वक्त्रेणा निर्वेगिनः भक्षयन्ति चर्णे तदुत्पन्नान् महासुरान् एवमेषयं दैत्यं क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोपत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतमः मुखेन काले जगृहे रक्तबीजस्य शोणिताम् अतो सा वा जगानाथ गद्या तत्र चण्डिकाम् न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहातु बहुशुश्रावशोणिताम् यतस्तस्तवक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता यस्या रक्तपातान् महासुरा तांसखादा चामुण्डा पपोतस्य च शोणितां देवी शूलेन वज्रेण बाणेरसिभिरिष्टिभिः जगान रक्तबीजं तं चामुण्डा पीतशोणितां सपपातमहि पृष्ठे शस्त्रसङ्गसमाहता निरक्तश्च महिपाल रक्तबीजा महासुरा ततस्ते हर्षमतुलं वापो श्रीदशा नृप तेषां मातृगणो जातो न नर्ता शृङ्गमदोद्वतः ओं सर्वमङ्गलमाङ्गल्ये शिवे सर्वासाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमः।